प्रिया महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ जातवेदसे सुनवामसोममरादिगतो निदहाति वेदः सनः परिषदति दुर्गानि विश्वानावेव सिन्धुं दुरिताद्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले जुजुष्टाः दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं पारज्ञानव्य अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृथ्वी बहुलान उर्वी भवदोहकाय धनयागिषिण्योः विश्वानि नो दुर्गः जातवेदस्सिन्धुर्ननाम दुरितादिपर्षिः अग्ने अत्रिमन्मनसा गृणानः अस्माकं बोध्यमिता तनूनः मुनिगणनिषेव्यमान प्रत्यक्षे भवन् निज सरल समज्जरणमज्जन निखिल पापनाशन दीर्घा सिद्धितस्य नमस्मि प्रथमजारुता पूर्वं देवेभ्यो अमृतस्य न भागी यो मा ददाति सयिते मम वाह अहमन्नमन्नमदन्तमास्मि अहं विश्वं भुवनमध्यभवा सुवर्णज्योतिः। हरिः ओम्। अथर्वणवेदप्रिये अथर्वणवेदसेवा मम